अथ श्रीसत्यसन्तुष्टस्तुतिः सत्ये नारायणे तुष्टो भक्तिभारेण यः सदा सत्यसन्तुष्टनामानं यतिराजं तमाश्रये असन्तुष्टो हि सत्यां यो वैराग्याधिक्यतः सदा सत्यसन्तुष्टनामानं यतिराजं तमाश्रये सत्यं यः स्थापयन्वादे सन्तुष्टो वृषवद्बली सत्यसन्तुष्टनामानं यतिराजं तमाश्रये सत्ये सात्यवतेयोक्ते सन्तुष्टो यः सदा सुधीः सत्यसंतुष्टनामानं यतिराजं तमाश्रये सत्यपूर्वे तु सङ्कल्पे सन्तुष्टस्वगुरौ चयः सत्यसन्तुष्टनामानं यति तमाश्रये श्रीसत्यात्मकृतेयं श्रीपञ्चपद्यीसुखप्रदा पठतां शृण्वतां चैव भक्तानां नात्र संशयः इति श्रीसत्यात्मतीर्थविरचिता श्रीसत्यसन्तुष्टस्तुतिः